नमस्ते नमो अथो एषदिस्तवारे अस्मन्निदेवं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे दिशाञ्चपतये नमो नमस्तेभ्यो नमः पशूनां पतये नमो नमस्तस्मिञ्जराय दिशीपते पतीनां पतये नमो नमो पुरुषाय निव्यादिने नाम पतये नमो नमो देशायो पतिने पुरुषाणां पतये नमो नमो भवस्ये जगदां पतये नमो नमो रुद्राय ताविने क्षेत्राणां पतये नमो नमः सूताय अन्त्याय नाम पतये नमो नमो रोहिताय सपतये वृक्ष पतये नमो नमो मन्त्रिणे वाणिजाय वृक्ष पतये नमो नमो भवन्तके वायुस्तुताय औषधीनां पतये नमो नमो उच्चे घोषाय पतये पतीनां पतये नमो नमः कृष्णवीताय धावके सत्वनां पतये नमः नमः सकमानाय निव्यादिनां व्याधिनीनां पतये नमो नमः तद्वाय शङ्किने देहानां पतये नमो नमो निशङ्किने चिलिपते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः शुद्धाविद्योगिकां सत्याविष्टतां पतये नमो नमः वृन्दानां पतये नमो नमो पतये नमो नमः विष्मद्योदन्भाविभ्यश्च वो नमो नमः तद्बाल्येभ्यः प्रददानेभ्यश्च वो नमो नमः इष्टभ्यो विसृजभ्यश्च वो नमो नमो सेभ्यो विद्येभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विद्येभ्यश्च वो नमो नमः गणाभ्यश्च कुम्भलेभ्यश्च वो नमो नमः कृच्छेभ्यो कृच्छपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरुदेभ्यो विष्णुदेभ्यश्च वो नमो नमो महद्भ्यः क्षुद्रेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यस्तग्रहेतृभ्यश्च वो नमो नमस्तक्षत्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिटेभ्यो शारेभ्यश्च वो नमो नमः कृष्णभ्यो जन्मकृभ्यश्च वो नमो नमः प्रवेशभ्यश्च वो नमो नमः स्वभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च प्रभृतये च नमो नीलग्रीवाय श्रीकण्ठाय च नमः कपद्दिने च पितृव्याय च नमः सहस्राक्षाय च नमो गिरिशाय च पुरुषाय च नमो वीरष्टमाय च श्रीमते च नमो तस्वाय च वामनाय च नमो वृते च वर्षीयते च नमो वृद्धाय च प्रवृत्तये च नमो आर्याय च प्रथमाय च नमो आश्वेशाय च नमः शीघ्राय च शीघ्राय च नमो भूर्याय च वस्वन्याय च नमः शोधस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्णाय च अपराय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च मुक्तियाय च नमः सोभ्याय च प्रसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च प्रसाम्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः श्रेणाय च सुरदाय च नमः सूराय च वृन्दते च नमो पद्मने च प्रवृतने नमो बिल्मिने च कपतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च आनन्याय च नमो सर्वे च पुरुषाय च नमो दुर्गाय च प्रेताय च नमो निशङ्गिने च श्रीमते च नमः स्तेष्णे च युधिने च नमः स्वायुधाय च दधमने च नमः श्रुत्याय च पत्याय च नमः काट्याय च रीप्याय च नमः सूद्याय च हरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च आट्याय च नमो वर्ष्याय च वर्षाय च नमो वेद्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमो वाद्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च प्रभृते च नमो उग्राय च भीमाय च नमो देवताय गुरुदेवताय च नमो अन्त्रे च प्रीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च सुतराय च नमः देव्याय च भूर्याय च नमः पार्याय च आभार्याय च नमः प्रतरणाय च चोत्तरणाय च नमः आधार्याय च अनार्याय च नमः शस्त्याय च वेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः हिरण्याय च प्रवद्याय च नमः विंशुलाय च क्षेणाय च नमः कवर्णे च पुलस्ते च नमो गोट्याय च कृत्याय च नमः सल्प्याय च विनिक्याय च नमः काट्याय च दत्तरेटाय च नमो प्रदय्याय च वेश्याय च नमः पाकुसव्याय च रजस्याय च नमः शिष्याय च हरित्याय च नमो लोप्याय च औलप्याय च नमो भूव्याय च सूर्याय च नमः पन्याय च वर्णसद्याय च नमो उपकर्माणाय च आभितते च नमः आज्यते च प्रकृतते च नमो वक्रिकेभ्यो देवानागमृतेभ्यो नमो विष्णुभ्यो नमो विष्णुपत्येभ्यो नमः निरतेभ्यो नमः आमीवत्तेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहिता
येषां पुरुषाणां येषां पशूनां मा रोमो येषां किञ्चनामवत् या ते रुद्रशिवातनो शिवाश्वामेश्वरी शिवा रुद्रस्य वेषजी तया नो मृडजीवसे इमाकं रुद्राय पदे पवने क्षेत्वीराय प्रपरामहे पतिं यथा न श्रमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादरं मृडानो रुद्रोतनो मयस्तुति क्षेत्वीराय नमसावदेवते यच्छञ्जयोश्चमदयाग्रेष्टातदश्यामतो रुद्रप्रणीतौ मानो महान्तपदमानो अर्पकं मानोक्षन्तपदमानो उक्षितं मानो परीपितरं मोदमातरं प्रिया मानस्तन्वो रुद्ररीशः मानस्तोकेतनये मान आयुष्मानो घोषमानो अश्वेश्वरीशः वीरान् मानो रुद्रवामितो परीरविश्वन्तो नमसा विदेवते आराध्य गोप्नोदपोरुषज्ञे चैवीराय सुनमस्मेते अस्तु रक्षाजनोति च देव पुरोहिता शर्म यच्छन्ति परः आहास्तु हि ृणादित्ये रुद्रस्तवानो अन्यन्ते अस्मन्यो वन्तु सेना आह परिणो रुद्रस्य हेते प्रणक्तपरिद्वेषस्य धर्मदर्घायोः अवस्थिरामगवद्यस्तरश्वमीढस्तोकायतनयाय वीरुष्टमशुतमशिवो न सुमनाभः परमे वृक्षायुधं निधाय कृत्तिं वसान् आचरविनाकं विप्रदागहि विकिरितविलोहितनमस्ते स्मृतः यास्ते सहस्रगं येतयो नमस्मन्युपपन्तुताः सहस्राणि सहस्रता वावोस्तव हेतयः तासामीशानो भगवत्पराशीनामकाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याः तेषां सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महद्यर्णवे अन्तरिक्षे भवाभिः नीलग्रीवाश्रीकण्ठाः शर्वादः समाचराः नीलग्रीवाश्रीकण्ठादिवगुं रुद्रोपश्रिताः ये वृक्षेश सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्रवर्तिनः ये अन्येषु विद्यन्ति पात्रेषु भूतोजनान् ये पदान्पतिरक्षैलवृधाय विविधः ये तीर्थानि प्रचरन्ति सुखावन्तो निशङ्गिनः ये एतावन्तश्च भूयागं सस्य दिशो रुद्रापतस्थिरे तेषां सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोदीचे दशोद्वास्तेभ्यो नमस्ते नो मृडयन्ते विष्णो वैष्णवोद्वे स्थितं भोजपे ददामि त्र्यम्बकं त्र्यम्बकं मृत्योर्मुक्षीयमामृता यो रुद्रो अग्नो यो अस्यो सदेश्यो रुद्रो विश्वापवनादिवेशतस्मै रुद्राय नमोऽस्तु नमर्पणीयस्पृशस्तन्वायो विश्वक्षिषैर्वेदस्य यक्ष्वामहेसौ मनसाय नमो नमो विद्देवस्रन्दस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववे एषयोऽयं शिवाभिवर्षणः एते सहस्रमैतं वाचा मृत्योमत्यायन्तवे तान्यक्षमाय सर्वान् वैयामहे पृथिवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां चन्द्रस्य रुद्रो मामिशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णु सजोषते मावर्तन्तु वाङ्गिरः युम्नैर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे शोकश्च मे सावश्च मे सुरश्च मे जोलश्च मे स्वश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च महादीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे बलश्च मे ओदश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे कानि च मे स्थानि च मे परोगंश च मे शरीराणि च मे ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे वामश्च मे परश्च मे परश्च मे जयमा च मे वरिमा च मे महिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धं च मे बुद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वचश्च मे तिजश्च मे क्रीडा च मे मोदश्च मे दातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेत्रं च मे भूतं च मे भविष्यश्च मे सुगं च मे सुपदं च वरुद्धं च वरुद्धश्च मे भक्तं च मे कृत्यश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे इन्द्रा च मे गत्ता च मे देवश्च मे दुतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सूक्ष मे प्रसूच्च मे धीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवागश्च मे दीर्घायुत्वं च मे नमित्रं च मे वयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे जं च मे शान्ति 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 ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवतो दैशवे नमः नमस्ते सुतन्वने वाहव्यामुदते नमः या दैशशिवतमा शिवं भगवते धनुः शिवाशरव्याया तपतया नो रुद्रमणय
या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्तापि चाकृषीः यामिषं गिरिशन्तहस्ते विवर्षस्तवे शिवां गिरिकृतां गुरुमाहि पुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिच्छगते शुभं सुमनासत् अद्य बोधतिलका प्रथमो दैव्याभिषक् अहि विष्णुसर्वान् जन्मयन् सर्वाश्च यातु धान्यः असौ व्यस्ताम्रो अर्णोधमस्तु सुबलः ये चेमागं रुद्राभियो विश्वशतासहस्रशो वैशाखुण्डेन धीमहे असौ यो सर्पतनीरग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदार्यः उदैनं विश्वाभूतानि सर्वशो प्रयात्नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय वेणुषे अतो ये अस्य सत्त्वानो वन्देभ्यो करन्नमः प्रमुञ्चदन्वनस्तु याश्च ते हस्तैषवत्परादा भगवोप अवदत्तदनुष्मकं सहस्राक्षशते ऋषिदेशल्यानां काशुभो न सुमनाभव विज्जन्नरप्रवर्तिनो विशल्यो बाणवागम्बुत अनेशन्नशेषवापरस्य शङ्करिः या ते हेतुर्मेडुष्टमहस्ते बभूव ते तनुः तयास्मान् विश्वलक्ष्मेक्षया परिभुज नमस्ते अस्वायुधायानाथाय कृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिचेतन्मनो हेतुरस्मान् विश्वतः अतो ये श्रीस्तवारे अस्मन्निदेहितं नमो हिरण्यवाहवे सेनान्येषां पतये नमो नमः हरिकेशेभ्य पशूनां पतये नमो नमस्तस्मिञ्जराय श्रीमते पतीनां पतये नमो नमो वपुषाय विव्याजिनेन्नानां पतये नमो नमो हरिकेशायोपवीजिने पुष्टानां पतये नमो नमो अवस्थे जगां पतये नमो नमः रुद्राय तदाभिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो वन्दये वायुवस्त्राय औषधीनां पतये नमो नमः उच्चाय घोषाय क्रन्दे पतीनां पतये नमो नमः कृष्णवीताय तावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनीनां पतये नमो नमः कर्वाय शिविने सेनां पतये नमो नमो शरणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचैरवे अपरिचारण्यानां पतये नमो नमः स्वर्गाविद्योदिवागं सत्योष्टतां पतये नमो नमो सिमद्यो नक्तञ्चरत्यप्रवृत्तानां पतये नमो नमः कुक्षीषणे गिरिशराय कुरुञ्चानां पतये नमो नमः इषमद्यो दन्वाविभ्यश्च वो नमो नमः दन्वानेभ्यः प्रजदानेभ्यश्च वो नमो नमः आयश्चद्यो विसृजद्भ्यश्च वो नमो नमः सद्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च शिरानेभ्यश्च वो नमो नमः समद्यो जागृभ्यश्च वो नमो नमः ज्येष्ठभ्यो तावद्भ्यश्च वो नमो नमः सभाभ्यश्च समापतिभ्यश्च वो नमो नमः श्रेभ्यो अश्वपतिभ्यश्च वो नमः महाव्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमो गणाभ्यश्च ब्रह्मदेभ्यश्च वो नमो नमो गुच्छेभ्यो कृत्समतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्केभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमः सत्यर्थोदकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः शिवेभ्यो दन्वकृभ्यश्च वो नमो नमः मृगेभ्यः शरेभ्यश्च वो नमो नमः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय नमः शर्वाय च पुष्पतये च नमो नीलग्रीवाय श्रीकण्ठाय च नमः कवर्तिने च व्युत्तके नमः सहस्राक्षाय च धनुर्णे च नमो गिरिशाय च श्रीकृष्णाय च नमो वीरिष्टमाय च सुमते च नमो हृष्टाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धये च नमो अग्रियाय च प्रथमाय च नमः आश्रये च आजिराय च नमः शीघ्रियाय च शीघ्राय च नमो भूर्भ्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अग्रजाय च नमो मध्यमाय च कल्पहाय च नमो जगन्याय च विज्ञाय च नमः सोव्याय च संज्ञाय च नमो याम्याय च क्षेम्याय च नमो रुण्याय च कल्याय च नमः श्रोव्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्रसेनाय च आश्रदाय च नमः शूराय च अवन्दरे च नमो वन्दने च वरुदिने च नमो बिर्मिने च कवचने च नमः श्रुताय च सेनाय च नमो दुर्भ्याय च अनन्याय च नमो कृष्णवे च कर्मशाय च नमो दूताय च प्रेताय च नमो निशङ्गिने च श्रीमते च नमः तीक्ष्णे च मेचाग्ने च नमः स्वायुधाय च सुरन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च पट्याय च नमः होष्याय च नमः नमो वेद्याय च विद्याय च नमः इन्द्रियाय च तप्याय च नमो वात्याय च रेष्माय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्कराय च वसुपते च नमो उग्राय च भीमाय च नमो अग्निदेवताय च दूरेवताय च नमो हन्त्रे च हनीयसे च नमो विक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे नमः योगवे च नमः शङ्कराय च मित्राय च नमः शिवाय च शिवतराय च दीप्ताय च आर्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आधार्याय
आर्याय च लाद्याय च नमः षष्ट्याय च भेन्याय च नमः सिकर्याय च नमः वाक्याय च नमः हिरण्याय च पट्याय च नमः किंशलाय च क्षेणाय च नमः कवर्जने च मदस्ते च नमः घोष्ट्याय च गृह्याय च नमः स्तन्याय च ऐक्याय च नमः काट्याय च नमः नमो हृदयाय च विवेश्याय च नमः पाकं सत्याय च रजस्याय च नमः शिष्टाय च गलित्याय च नमः लोप्याय च लोप्याय च नमः भूम्याय च सूर्याय च नमः पण्याय च वर्णसत्याय च नमः प्रमाणाय च विघ्नते च नमः आज्ञदते च प्रज्ञदते च नमो विकिरेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो चिन्वत्केभ्यो नमः निरतेभ्यो नमः नीवत्केभ्यः द्रावे अन्नसस्वते दरिद्रण्डीललोहिता येषां पुरुषाणां येषां पशूनां वेमा रोमो येषां किञ्चनामवद या ते रुद्रशिवा तनो शिवा विश्वाह पेशजी शिवा रुद्रस्य पेशजी तया नो मृडजीवसे इमागं रुद्राय तवदे वर्धिने क्षेत्रीराय प्रदामहे मतिं यथा न शमदद्दिवदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननादरं रुडानो रुद्रोतनो महेस्मृति क्षेत्रीराय नमसा विदेमते यच्छञ्चयोस्तमनुराय जयपिता तदस्यामतो रुद्रप्रणीतो मानो महान्तमुदमानो भगम्मानो क्षत्रमुदमानोक्षितं मानो पदी पितरं मोदमातरं प्रियामानस्तनवो रुद्रेशः मानस्तोकेतने मान आयुष्मानो कोशमानो अश्वेश्वरीशः ईरान्मानो रुद्रपामितो मदे आराधे वीराय सुम्नास्नेते अस्तु रक्षातनवदितदेव भ्रूभुधाशनशर्मयसपरवाः वेदिसुरकर्पसदम्युवानं भुगन्यविमत्समुग्रं रुराजरित्रेरत्रस्तवानो नन्यन्ते अस्मन्योपलुसेनाः परिणो रुद्रस्य हेत्रिर्गुणकमरित्वेषस्तुतर्मद्रगायोः श्रीरामगौतमस्तनिष्ठवीडस्तोकायतनयाय मेलया वीडष्टमशपतमशवो न सुमनामः परमे वृक्षायुधं निधाय मृत्युमुसानाचरणाग्निप्रदाभिः विकृतिलोहितमस्ते स्मृमकः यास्ते सहस्रं हेतयोन्यमस्मन्युपवद्धाः सहस्राणि सहस्रधा बाहुस्तमे हेतयः तासामीशानो भगवत्पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रागोम्याः वेशाकं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्किरणवे अन्तरिक्षे भवाभिः नीलग्रीवाशतिकण्ठाः शर्वादः क्षमाचलाः नीलग्रीवाशतिकण्ठादिवगुं रुद्रापक्षिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विश्वासकवर्धिनः ये अन्येषु विद्यन्ति पात्रेषु कृपतो जनान् ये पदाम्पदेक्षयमृदायुक्तः ये तीर्थानि प्रचरन्ति शिरावन्तौ निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राभस्त्रे तेषागुं सहस्रयोजने वदन्मानि धर्मसि नमो रुद्रेभ्यो ये पृथिव्यामे एकतरिक्षे ये दिव्ये शामन्नं वातो वर्षमिषवस्तेभ्यो दशप्राचीर्दश दक्षिणा दश प्रतीचीर्दशोत्तीचीर्दशोद्वास्तेभ्यो नमस्ते नो मृदयकृते दशमो यश्च नो यैष तदम्भोजमे ददामि त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनान् मध्योऽहं श्रीयमादात् ऊर्चमे सुमृदाचमे पयश्चमे रसश्चमे घृतञ्चमे सग्निश्चमे सपीतिश्चमे कृषिश्चमे वृष्टिश्चमे जैत्रञ्चमे औद्भिद्यञ्चमे रयिश्चमे रायश्चमे पुष्टञ्चमे पुष्टञ्चमे विभुचमे प्रभुचमे बहुचमे भूयश्चमे पूर्णञ्चमे पूर्णधरञ्चमे श्रीश्चमे भूयवाश्चमेन्द्रञ्चमे शुश्चमे भीहेश्चमे यवाश्चमे आशाश्चमे तिलाश्चमे मुद्गाश्चमे कल्वाश्चमे गोधूमाश्चमे मसुराश्चमे प्रियङ्गवश्चमे नवश्चमे श्यामाकाश्चमे दीवाराश्चमे अस्माश्चमे मृत्तिकाश्चमे गिरेश्चमे पर्वताश्चमे सिकदाश्चमे वनस्पतयश्चमे हिरण्यञ्चमे यश्चमे सीसञ्चमे त्रपुश्चमे श्यामञ्चमे लोहञ्चमे ग्रीष्मापश्चमे वीरुदश्चमोषधेश्चमे कृष्णवध्यञ्चमे कृष्णवध्यञ्चमे ग्राम्याश्चमे बसवारण्याश्च यज्ञेन कल्पन्तां मित्रञ्चमे विद्यश्चमे भूतञ्चमे भूतिश्चमे वसुचमे वदतिश्चमे कर्मचमे शक्तिश्चमे एकश्चमे गतिश्चमे अग्निश्चमे इन्द्रश्चमे सोमश्चमे इन्द्रश्चमे सविताश्चमे इन्द्रश्चमे सरस्वतीश्चमे इन्द्रश्चमे भूषाश्चमे इन्द्रश्चमे बृहस्पतिश्चमे इन्द्रश्चमे मित्रश्चमे इन्द्रश्चमे वरुणश्चमे इन्द्रश्चमे त्वष्टाश्चमे इन्द्रश्चमे दाताश्चमे इन्द्रश्चमे इन्द्रश्चमे विश्वेश्चमे देवा इन्द्रश्चमे पृथिवीश्चमे इन्द्रश्चमे अन्तरिक्षश्चमे इन्द्रश्चमे द्यौश्चमे इन्द्रश्चमे दिशश्चमे इन्द्रश्चमे मूर्धाश्चमे इन्द्रश्चमे प्रजापतिश्चमे इन्द्रश्चमे अगुंश्चमे ओम शांति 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 ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवभुवोऽते नमः नमस्ते अस्तुतन्मने बाहुभ्यां तते नमः या देशशिवतमा शिवं बभूवते तनुः शिवाशरव्याय उदयानो रुद्रमणय या ते रुद्रशिवा तनोरघोरापावकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताविचाकशीः यानुषं गिरिशन्तहस्ते विवर्षस्तवे
शिवाङ्गिरकृतां गुरुवायुं श्रीपुरुषं जगत् शिवेन वचसात्पाकिनिशाक्षावदामसि यथा नः सर्वं जगदेक्ष्मकुं समनासत् अद्यवोचनवक्त्रापदमोदेव्यो विषग अहेयुष सर्वान् सर्वाश्रयात्वान्यः असौ व्यस्ताम्रो अरुणोपपक्षसुमङ्गलः ये क्षेमागं रुद्राभिलो दिक्षसुता सहस्रशो वैशाखं भेडहीमहे असव्यो सर्पतिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदार्यः उदैनं विश्वाभूतानि सदृशो गृणयातिनः नमो अस्तुनीलग्रीवाय सहस्राक्षाय वीडुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो नमः प्रमुञ्चजन्मनस्तु योगाग्नयोज्याम् याश्च ते हस्तेषु अपरातावगोः अवदत्तदलस्त्वं सहस्राक्षशते शते विशेषशयानामुकाशुभो नः सुमनाभव व्यञ्जन्तरत्ववर्धिनो विसर्जो वाणवागुम्बुध अनेशन्नशेषो आपरसंशङ्कतिः याते हेतुर्मेडुष्टमहस्ते बभूवदेतनुः तस्मै लक्ष्मया परिभुज नमस्ते अस्मायुधायानातताय कृषवे उवाभ्यां तते नमो बाहुभ्यां नवदन्वने परिवेदन्वने हेतुरस्मान् रक्तु विश्वतः अथो येषुतिस्तवारे अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिञ्जराय जीवदेवतीनां पतये नमः नमो बभ्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीदिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्रायातुलादिने क्षेत्राणां पतये नमो नमः सूताय हत्याय वनानां पतये नमो नमो रोहिणाय सपदये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिनाय कक्षाणां पतये नमो नमो पुनर्कये वायुवस्तुताय औषधीनां पतये नमो नमो उच्चये कोशाय ग्रन्थे देवतीनां पतये नमो नमः कृष्णपीठाय पतये नमः नमः सामानाय व्याधिनीनां पतये नमो नमः भगवाय शङ्गिने स्तेनानां पतये नमो नमो निशङ्गिने सुतमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्वायूनां पतये नमो नमो निचैरवे परिसरायारण्यानां पतये नमो नमः श्रुताव्योदिगान्तव्योषणतां पतये नमो नमो सिमद्यो रक्तचरद्यप्रकृतानां पतये नमो नमो श्लीष्णे गिरिचराय कुलञ्चानां पतये नमो नमः ईशमद्योदन्वागभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रञ्जदानेभ्यश्च वो नमो नमः आयश्चद्यो विसर्जद्भ्यश्च वो नमो नमः वस्त्रद्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्यो जाग्रद्भ्यश्च वो नमो नमः स्तिष्ठद्यो तावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमः गणाभ्यश्च कुम्भलिभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विष्णुरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुद्रेभ्यश्च वो नमो नमो रतेभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तभ्यो सकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुण्यश्रेयेभ्यो निशालेभ्यश्च वो नमो नमः इषकृभ्यो दन्तकृभ्यश्च वो नमो नमो कृतेभ्यश्च वो नमो नमः श्वपश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय नमः शर्वाय च वसुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्धिने च कृत्तिकेशाय च नमः सहस्राक्षाय च तदन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मीडुष्टमाय च सुमते च नमो रसाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च आदिराय च नमः शीघ्रियाय च शीघ्राय च नमो ऊर्व्याय च संध्याय च नमः स्रोतश्चाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च वृद्ध्याय च नमः सोऽभ्याय च प्रत्सर्याय च नमो याम्याय च श्रेण्याय च नमः वृहर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आश्रदाय च नमः शूराय च औविन्दते च नमो वर्मिणे च वरोधने च नमो वर्मिणे च कवचिने च नमः श्रुताय च श्रुतेनाय च नमो दुर्भ्याय च आनन्द्याय च नमो दर्शवे च प्रमुषाय च नमो दूताय च प्रेताय च नमो निशङ्गिने च श्रुतते च नमः तीक्ष्णे च वेशाय युधने च नमः स्वायुधाय च सुदन्वने च नमः सत्याय च वत्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च आवट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो ईद्र्याय च तप्याय च नमो वास्त्याय च रैष्ण्याय च नमो वास्तव्याय च वास्तुवाय च
नमः सोमाय च रुद्राय नमस्ताम्राय चारुणाय नमः शङ्काय नमस्पदे नमो उग्राय नमो गिरेवायूरेवाय नमो मन्त्रे जनीरे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमयोगवे नमः शङ्कराय नमः स्कराय नमः शिवाय च शिवराय नमः दीप्याय गौर्याय नमः पार्याय च वार्याय नमः प्रतरणाय चोत्तरणाय नमः आचार्याय च लाभ्याय नमः षष्ठाय च मेन्याय नमः सिकत्याय च प्रभात्याय च नमः हिरण्याय नमः पत्याय नमः निकुंसिलाय क्षेणाय नमः प्रवर्तने नमस्ते नमः भवत्याय च कृत्याय नमः स्तल्प्याय च केश्याय नमः काट्याय च हरेष्टाय नमः हृदयाय च हेष्टाय नमः पागं सप्याय च रजस्याय नमः शुष्याय च हृत्याय च नमो लोप्याय च मलप्याय च नमो ऊर्व्याय च सूर्याय च नमः पन्याय च मन्दसत्याय च नमो भगरमाणाय च विघ्ने च नमः अक्षिदते च प्रकृदते च नमो वक्रिदेभ्यो देवानागं मृतहेभ्यो नमः वक्षीनिदेभ्यो नमः वचनकृतेभ्यो नमः अनिर्हतेभ्यो नमः वीवत्तेभ्यः द्रावे अन्धसस्पदे दरिद्रण्डीललोहिता येषां पुरुषाणामेषां वसूनां मावे मारोमो येषां किञ्चनाममथ या ते रुद्रशिवा तनो शिवा विश्वाः वेशति शिवा रुद्रस्य वेशति तया नो गृणसीकसे इमागं रुद्राय नवदेकवर्तिने क्षयवीराय प्रपरामहे मतिम् यदा नश्यमषड्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननाथुरम् रुडानो रुद्रोदनो मयस्प्रतिक्षयद्वीराय नमसावदेमसे यच्छन्द्रयोष्टमनुरायुले विदातदश्यामको रुद्रप्रणीतौ मानो महान्तपदमानो अग्रगमानो वक्षन्तपदमानो रुक्षणम् मानो पदीप्रितर्मोदमातनप्रियामानस्तर्वो रुद्ररीरसः मानस्तोकेतुर्ययमानो आयुषमानो घोषमानो अश्वेशरीरसः वीरान्मानो रुद्रपामिदोपतेर्ह विष्मन्दो नमसावदेमते आराप्ते गोप्नोदपौरुषज्ञे क्षयद्वीराय सुं नमस्मेते अस्तु रक्षात्नो अधिशदेव भूषदाशनः शर्म यच्छद्विपराः सुरभिस्तुतर्कर्तसदम्यवानं मृगन्नवीभोत्मनुभद्रं राजरित्रेर्द्रस्तवानो अन्यन्ते अस्मिन्निपवन्तसेनाः परिणो रुद्रश्चेतुर्मणित्वपरिद्वेषस्य दुर्मतरगायोः अवस्थिरामृगोदस्तरिष्वमीडस्तोकायतनयाय मृणय श्रीकृष्णमशुतमशिवोनः परमे वृक्षायुधं निधाय कृत्यं प्रधान आचर विनाकं विप्रदागहि विगिरितविलोहितमस्ते सर्वगवः व्यास्ते सहस्रपुंहेतयोन्यमस्मन्यवबन्धुताः सहस्राणि सहस्रदा बाहवोस्तरहेतयः पाठामीशानो भगवत्पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिपुञ्जाः तेषां सहस्रयोजने वदन्वानि जन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे मवामते नीलग्रीवाशतिघण्टाः शशिपालः क्षमाचलाः नीलग्रीवाशतिघण्टादिवं रुद्रापश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयोपशिखासक्रवर्जिनः ये अन्येषु विरजत्रिपात्रेषु विपदवचनान् ये पदाम्पदरक्षयैरुदायमिदः ये दीर्घानि कृष्णन्ति शिरावन्तो निषङ्गिनः ये एतावन्तस्य पूजागं सत्यदिशो रुद्रापदत्रे तेषागं सहस्रयोजने वदन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यामेऽन्तरिक्षे एतुपि येषामन्नं पादो वर्षमिषवस्तेभ्यो दश प्राचीर्दशदक्षिणा दशप्रदीचीर्दशोत्तीचीर्दशोद्वास्तेभ्यो नमस्ते नामृडयन्तते यं विष्णो यश्च नोद्वेषितं बोधिं वे ददामि त्र्यम्बकं मिलामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमिव वन्दनान् मृत्यो श्रीमहादाराधयो रुद्रो अन्वयो अप्स्यवोषधीशयो रुद्रो विश्वाभुवनाद्वेष तस्मै रुद्राय नमो अस्तु तमुष्टिः श्रीसन्नल्पाय विश्वशक्षैर्वेषदस्य इक्ष्वामहेशो मनसाय नमो विद्रेवमसरन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एषजोयं शिवाविमर्शनः एते सहस्रमहितं वाचा मृत्योपत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वेदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां गतिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अगुं
प्रतिप्रस्थानश्च मे मित्रश्च मे मन्त्री च महाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुद्गीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थिवश्च मे आर्योजनश्च मे इन्द्रश्च मे वर्गिश्च मे वेदश्च मे दृष्टियाश्च मे सुदश्च मे कपदाश्च मे ग्रावाणश्च मे सर्वश्च मे उपरवाश्च मे विश्वमणेश्च मे द्रोणकलशश्च मे वायव्याश्च मे भूतपृश्च माधवनीयश्च माग्नि ऐन्द्रश्च मे हविर्दानश्च मे ग्रहाश्च मे सलश्च मे पुरोडाशाश्च मे पचदाश्च मे वप्रदश्च मे स्वकाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवीश्च मे दितिश्च मे अदितिश्च मे द्यौश्च मे शक्वरीरङ्गलयोश्च मे यज्ञेन कल्पन्तामश्च मे सामश्च मे स्वामश्च मे यजश्च मे दीक्षा च मे तपश्च मदश्च मे ओरात्रयो ओर्दृष्ट्या बृहद्रतन्तरेश मे यज्ञेन कल्पेतां गर्भाश्च मे वत्साश्च मे त्रयश्च मे त्रयीच मे दिव्याश्च मे दित्यौहीच मे पञ्चाभिश्च मे पञ्चाभिच मे त्रिवच्चश्च मे त्रिवच्चाच मे तुर्यवाच मे तुर्यौहीच मे पष्टवाच मे पष्टौहीच मौक्षाच मे तुषाच मरुदवच्च मे वैहच्च मे रण्वाच मे यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकादश मे तिस्रश्च मे पञ्चदश मे सप्तदश मे नवदश मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवदश मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे सदष्टश्च मे नवदश मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे सदश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाचिष्ठप्रसवच्चाप्रतिजस्य प्रसवस्य शान्त्यायश्चान्त्यश्च भुवनश्च इडादेवहो मनुर्यज्ञनिर्बृहस्पतिरुक्तामदानि सगुंसि तद्विश्वे देवासोक्तवाच प्रतिविमा कर्मा माहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमतिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मादेवा मधुशोभायै अनुमदन्तो ॐ शान्ति शान्ति शान्तिः सहस्राक्ष सहस्रपाद सभूमिन् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुषे वेदं सर्वं यद्भूतं यच्च भव्यम् उदानदत्तशेषानः यदन्येनातिरोहति एतावानस्य महिमा अथोऽध्यायागस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽब्धौ दैत्पुरुषः पादोऽस्येहापवात्मनः तथो विश्वं चक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजोऽधिपुरुषः स जातोऽत्यरिष्टत पश्चात् पूर्वतो पुनः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयज्ञः शरद्कविः सप्ताश्चासन्परिदयः त्रिसप्तसमिदकृताः देवा यद्यज्ञं तन्वानाः अवत्नं पुरुषं पशुं तं यज्ञं परिक्षिप्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्याविशेश्चये तस्मात् यज्ञात् सर्वभूतः समृतं पृषदाज्यं पशुपुस्ताकश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वभूतः सामान्य जग्रे छन्दागुं यजति तस्मादजायत तस्मादश्वा अजायन्त एकेचो वयाततः गावोः जग्रे तस्मात् जाता अजावयः यत्पुरुषं व्यददुः कथिता व्यकल्पयन् मुखं किमस्य गौ बाहु का भूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुविराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शेषोद्यो समवर्तत पद्भ्यां लोकिद्दिशश्रोत्रात् तथा लोकागुमुपकल्पयन् वेदाहमेतं पुरुषं महान्तम्
आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते दाता पुरस्ताद्य मुदा जहार चक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् वृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सयन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्मोदपृथिव्यैरसाच्छ विश्वकर्मणः समवर्तदादि तस्य शिव प्रचोदयात्। हर हर नमः पार्वतीपतये। ओम